प्रातस्मरामि गणनाथमनाथबन्धुं सिन्धूरपूर्णपरिशोभितकण्डयुग्मम् उत्तण्डविघ्नपरिखण्डनचण्डदण्डम् आगण्डलादिसुरनायकवृन्दवन्द्यम्। प्रातर्नमामि चतुराननवन्द्यमानम् इच्छानुकूलमखिलं च वरं दधानम् तं दुन्दिलं दिरदनाशिभयं च सूत्रम् पुत्रं विलासचतुरं शिवयोः शिवाय। प्रातर्भजालम्बभयदं निजभक्तशोक दावानलं सुरवरं वरकुञ्चरास्यम् अज्ञानकाननविनाशनहव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य। श्लोकत्रयमिदं पुण्यं यः पठेत् प्रयतः पुमान् प्रातरुत्थाय सततं स साम्राज्यमवाप्नुयात्।